श्रीगुरुभ्यो नमः। हरिः ओम्। रात्रिव्यख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियो ओदिता ऊर्वप्रा अमर्त्या निवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरुष्वसा आरमस्कृतोषसन् देव्या आयति अपेदुहासते तमाः सा नो अद्य यस्या आवयन्निते यामन्न विक्ष्महि निग्रामासो अविक्षदनिपद्वन्तो निपक्षिणाः निष्येनासस्ति दक्षिणाः यावया आवृत्या यवयस्तेनं ऊर्मे अथा न सुतरा भव उपमापेऽपि षत्तमः कृष्णं व्यक्तमस्थिता उषरिणेव यातया उपते गा इवाकरं वृणीष्वदुहितर्दिवः रात्रिस्तोमन्।